शान्तिः करचरणकृतं वा श्रवणनयनजं वा मानसं समे कामान् कामकामाय मह्यो कामेश्वरो वै श्रवणाददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोन्नमः। अन्तःशरदिपूरेषु गृहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वरो रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं ददाप आपो ज्योतिरसोऽमृतं ब्रह्मभोर्भुवस्सुवरम् ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों प्रदक्षिणयेन्ति यानि कानि च पापानि जन्मानयनजं वा मानसं सदा ब्रह्मणमुपहरति एतदैव यजमानाय तेजो ददाति रामराज्यं भोज्यं स्वाराज्यं वैराज्यं कारणे शिवं राज्यं महाराज्यमाधिपत्यमयन्द्रपुत्रपर्याय चाचर्वभौमधारवायिषा धाता पराब्धा पृथ्वीसमुद्रपर्यन्ताय एकराट् यशस्करं बलवन्तं प्रभुत्वन्दमैव राज्याधिपतिर्भगव नागाश्वपतिर्नराणां सुमङ्गल्यं शरदं दीर्घमायुः। जगदम्बिकायै नमः। आनन्दकर्पूरदिव्य नीराजनं सन्दर्शयामि नमस्करोमि। बोल जगदम्ब महाराज्ञी की दुर्गा भवानी माता की समस्त सन्मंगलानि सन्तु। हरि ओम तत्सत्। దేవికి ఒడి బియ్యము పొయ్యరే నగుమోమో నారాయణికి నైవేద్యము పెట్టరే అనురాగాన పూర్ణమ్మకు హారతులు యువరే ఆనందముందరే మల్లీల మాలలతో జాజీ విరజాజులతో జగదేకా మాతను కొలచి జయహారతులివ్వరే జేజేలు పాడరే జగదేకా మాతను కొలచి జయహారతులివ్వరే జేజేలు పాడరే। జగదంబికాయై నమః।